बालकः सः बालकः कः बालकः सः बालकः बालिका सा बालिका सा बालिका का बालिका सा बालिका पुस्तकम् तत् पुस्तकम् तत् पुस्तकम् किं पुस्तकम् तत् पुस्तकम् सः बालकः सा बालिका तत् पुस्तकम् कः बालकः सः बालकः का बालिका सा बालिका किं पुस्तकम् तत् पुस्तकम् सः ईश्वरः सा महादेवी कः ईश्वरः सः ईश्वरः सः वृषभः सः कार्मिकः चषकः सः चषकः कः चषकः सः चषकः सा दुर्गा सा द्रोणी सा दर्वी सा कूपी का कूपी सा कूप तत् सोपानम् तत् किम् तत् सोपानम् मंदिरम् तत् मंदिरम् सः कः सा का तत् किम्